श्रीपादुकासहस्रं रेखापद्धतिः श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि सूचयन्तीं स्वरेखाभिः सूचयन्तीं स्वरेखाभिः अनालेख्य सरस्वतीम् अलेखनीय सौन्दर्याम् आश्रये शौरिपादुकाम् मणिमौलिनिघर्षणात् सुराणां वहसे काञ्चनपादुके विचित्रम् कमलापति पादपद्मयोगात् अपरं लक्षणमाधिराज्यसारम् अभितः मणिपादुके स्फुरन्त्याः तव रेखाविततेः तथा विधायाः मुरवैरी पदारविन्दरूढैः अनुकल्पायितं आधिराज्यचिह्नैः रेखया विनमतां दिवौकसां मौळीरत्न मकरीमुखोत्थया पादुके वहसि नूनमद्भुतं शौरिपाद परिभोगलक्षणम् त्रिदशमकुटरत्न उल्लेखरेखापदेशात् परिणमयसि पुंसाम् पादुके मूर्ध्नि लग्ना
पादुके मूर्ध्नि लग्ना नरकमथनसेवा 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 सम्पदं साधयित्री सम्पदं साधयित्री सम्पदं साधयित्री नियतिविलिखितानां नियतिविलिखितानां निष्कृतिं दुर्लिपीनां निष्कृतिं दुर्लिपीनां पदकमलतलान्तः पदकमलतलान्तः संश्रितान्यातपत्र संश्रितान्यातपत्र ध्वजसरसिजमुख्यानि ध्वजसरसिजमुख्यानि ऐश्वरीलक्षणानि ऐश्वरीलक्षणानि अवगमयसि शौरेः अवगमयसि शौरेः पादुके मादृशानां पादुके मादृशानाम् उपरि परिणतैः स्वैः उपरि परिणतैः स्वैः देविरेखाविशेषैः देविरेखाविशेषैः स्नातापदावनिचिरम् परिभुज्य मुक्ता पादेन रङ्गनृपतेः पादेन रङ्गनृपतेः शुभलक्षणेन रेखान्तरैर्नवनवैः रेखान्तरैर्नवनवैः उपशोभसे त्वम् संस्कारचन्दनविलेपन पङ्कलग्नैः भक्त्या मुहुः प्रणमताम् त्रिदशेश्वराणाम् कोटिरकोटिकषणात् उपजायमानैः आभाति शौरिचरणात् अधिकानुभावा रेखाशतैस्तव पदावनि कापि रेखा पादावनि प्रतिपदम् परमस्य पुंसः
पादारविन्दपरिभोग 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 विशेषयोग्या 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 स्वाभाविकान् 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 शुभगभक्तिविशेषदृश्यान् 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 रेखात्मकान् वहसि रेखात्मकान् वहसि रेखात्मकान् वहसि पत्रलताविशेषान् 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 रेखापदेशतस्त्वं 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 प्रशमयितुं प्रलयविप्लवाशङ्कां प्रशमयितुं प्रलयविप्लवाशङ्कां प्रशमयितुं प्रलयविप्लवाशङ्कां वहसि मधुजित्पदावनी वहसि मधुजित्पदावनी वहसि मधुजित्पदावनी मन्ये निगमस्य मातृकालेख्यं मन्ये निगमस्य मातृकालेख्यं मन्ये निगमस्य मातृकालेख्यं रेखापद्धतिः मुट्टिट्टु कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।